सर्वेभ्यः श्रोतृवृंदारकेभ्यः राधावल्लभस्य त्रिपाठिनः मम विलसन्तु अभिवादनानि पुस्तकत्रयं मदीये काष्ठफलके विन्यस्तं वरीवर्ति सर्वाण्यपि त्रीणि पुस्तकानि एतस्य पुस्तकत्रयस्य पुस्तककदम्बकस्य वा सद्य प्रकाशितानि सन्ति। प्रथमं पुस्तकं वर्तते एतन् मदीयकरतलयोर्यत् विलसति वा तद्वर्तते विभ्रमविवेकमण्डनम्। आचार्य श्री मंडनमिश्र प्रणीत विभ्रमविवेकव्याख्यानम्। प्रणेतास्य ग्रन्थरत्नस्य वर्तते सच्चिदानन्दमिश्रः, सुप्रख्यातः नैयायिकः दार्शनिकः, भारतीय दार्शनिकानुसन्धानपरिषदः सदस्य सचिवः। अनेन सच्चिदानन्दमिश्रेण न्यायदर्शनमधिकृत्य नैके ग्रन्थाः प्रणीताः। नव्य चार्वाककारिकावली इति अत्यन्तमेव महनीयः ग्रन्थः एतस्य मौलिकः शास्त्रग्रन्थः एतेन प्रणीतो वर्तते। तद्विषये मया पूर्वमपि विमर्शः विहितः। यूट्यूबस्य अस्यां धारावाहिन्याम् इदं पुस्तकं विभ्रमविवेकमण्डनं सच्चिदानन्दमिश्रस्य इदं प्रथमतया 2500-सहस्रतमे अब्दे प्रकाशितं। प्रकाशकः वर्तते सदस्य सचिवः, भारतीय दार्शनिकानुसन्धानपरिषदः। इयं भारतीय दार्शनिकानुसन्धानपरिषत् नवदेहल्यां स्थिता वर्तते। शिक्षामन्त्रालये भारतसर्वकारे कार्यरता वर्तते। एवं दर्शनभवनं 36 तुगलकाबाद इंस्टीट्यूशनल एरिया, मेहरौली, बदरपुर रोड, नई दिल्ली 110006 इति संकेतः एतस्याः वर्तते। पुस्तकस्यास्य मूल्यं वर्तते 400 रूप्यकाणि। अस्मिन् पुस्तके मंडनमिश्र प्रणीतस्य विभ्रमविवेकस्य साङ्गोपाङ्गं सर्वाङ्गीणम् अध्ययनं प्रस्तुतम्। अत्र विभ्रमविवेकस्य प्रतिपाद्यम्। अत्र ख्यातिवादस्य या चर्चा मंडनमिश्रवर्येण विहिता, तत्र आत्मख्यातेः स्वरूपम्, अनिर्वचनीयख्यातेः स्वरूपं, ख्यातीनाम् अवान्तरप्रभेदाः, विभ्रमविवेकस्य ग्रन्थस्य शैली, विभ्रमविवेकग्रन्थस्य सारसङ्क्षेपः, आत्मख्यातौ युक्तयः, आत्मख्यातिनिराकृतिमुखेन असत्ख्यातौ युक्तयः, अख्यातौ युक्तयः, अख्यातौ दोषाः, अन्यथा ख्यातौ युक्तयः, अन्यथा ख्यातौ दोषाः, असत्ख्यातिवादसमर्थनं, भ्रान्तौ कारणानि, दोषाणां भ्रान्तिं प्रति कारणत्वं न भवितुमर्हति इति प्रभाकर मतम्। अख्यातेन संविदानुगुण्यमित्यन्यथा ख्यातिवादिनाम् आक्षेपः, अनिर्वचनीयख्यातौ युक्तयः इति सम्यग् ख्यातिवादस्य नाना वादान् परामृश्य मंडनमिश्रेण स्वकीयं मतं यदि स्थापितं तस्य सर्वाङ्गीणं परिचयं प्रस्तौति सच्चिदानन्दमिश्रवर्यः। विभ्रमस्य येऽपि सिद्धान्ताः सन्ति तेषु सिद्धान्तेषु कस्मिन् सिद्धान्ते को दोषः, कस्मिन् सिद्धान्तेश्च को विशेषः इति सर्वमेव ग्रन्थेऽस्मिन् विशदं विवेचितं। मंडनमिश्रेणापि विशदं विवेचनं विहितमेव विभ्रमविवेके। तस्य व्याख्याने सच्चिदानन्दमिश्रेण ग्रन्थस्य सर्वे विषयाः विशदं स्फोरिताः सन्ति। मंडनमिश्रेण प्रथमायां कारिकायामेव उक्तम्। अत्र सच्चिदानन्दमिश्रेण लिखितं भूमिकायां प्रथमस्यां कारिकायामिति अहं न बोद्धुं शक्नोमि कथं प्रयोगः स्यात्। मम अज्ञानवशात् कदाचित् नैव अहं जानामि, कदाचित् स्यात्। नैयायिकानां भाषा इयं वर्तते, तेषां तु अर्थरितात्पर्यं भवति, शब्दरितात्पर्यं न भवति। किन्तु प्रथमायां कारिकायाम् तावदेव साधु स्यात् इति अहं मन्ये। किन्तु प्रथमकारिकायां मंडनमिश्रेण यदुक्तम् आत्मख्यातिरसत्ख्यातिरख्यातिख्यातिरन्यथा परीक्षकाणां विभ्रान्तौ विवादात् सा विवेच्यते इति प्रतिज्ञावाक्यं मंडनमिश्रस्य वर्तते। इति वाक्यानुसारेण कास्काख्यातयो अस्मिन् विभ्रमविवेकाख्ये ग्रन्थे विवेचिता इति सांगोपांगं विषय समुपस्थापनं विधाय यत् प्रतिपादितं
तन्मुख्यतया भ्रान्तिविषयकाश्चत्वारः पञ्च वा सिद्धान्ताः भवन्ति। आत्मख्याति, असत्ख्याति, अख्याति, अन्यथा ख्यातिश्च। अनिर्वचनीयता ख्याति तत्र विशिष्य विवेचन पदवीम् अर्हति इति पंचसंख्याया अनिर्वचनीयता ख्याति योजनेन पूर्णं भवति इति पंचख्याति विचारः अस्मिन् ग्रन्थे यः विहितः। तत्र अनेके विवादास्पदं विषयाः सन्ति। तत्र मण्डनमिश्र सुरेश्वराचार्योरभेदो मण्डनमिश्र सुरेश्वराचार्योः अभेदः स्वीकृते वा न वा इति विचारः सच्चिदानन्दमिश्रेण विहितः। यदि अभेदः न स्वीक्रियते तर्हि षट्कृतयः मण्डनमिश्रस्य निर्विवादं स्वीकर्तुं शक्यन्ते। विभ्रमविवेकः, विधिविवेकः, भावनाविवेकः, ब्रह्मसिद्धिः, स्फोटसिद्धिः, मीमांसाभाष्य, अनुक्रमणिका च। सर्वेपि मण्डनमिश्रस्य एते ग्रन्थाः प्रकाश्यं गताः सन्ति, किन्तु विभ्रमविवेकस्य शुद्धा मात्रिका नैवोपलब्धा। यावन्ति संस्करणानि एतावता प्रकाशितानि सन्ति तानि सन्तोषप्रदानि न सन्ति। सच्चिदानन्दमिश्रः स्वयमेव विभ्रमविवेकस्य परिशुद्धं संस्करणं सम्पादयन् नास्ते। तस्य परिशुद्धसंस्करणस्य कृते यः सन्नाहः अनेन विधीयते तस्यैव प्रथमं चरणं विभ्रमविवेकव्याख्यानं तदीयम् एतद् वर्तते। अतएव भविष्यदनेहसि भविष्यत्काले वा विभ्रमविवेकग्रन्थस्य सर्वाङ्गीणं परिष्कृतं पाठालोचनसहितं संस्करणमसौ समुपस्थापयिष्यति इति वयं विश्वसिमः। तत्र मण्डनमिश्रस्य षण्णामपि ग्रन्थानां परिचयः अत्र प्रस्तुतः। अस्मिन् विभ्रमविवेकाख्ये ग्रन्थे असत्ख्यातिम्, आत्मख्यातिम्, अख्यातिम्, अन्यथाख्यातिं च विवेचयन् सर्वा इमा ख्याति निराकुर्वन् अनिर्वचनीय ख्यातिरेव स्वीकर्तव्या इति निराकुर्वतां होना इति करणीयं स्यात्। असत्ख्यातिम्, आत्मख्यातिम्, अख्यातिम्, अन्यथाख्यातिं च विवेचयतां सर्वा इमा ख्यातिः निराकुर्वताम् अनिर्वचनीय ख्यातिरेव स्वीकर्तव्येति वाचस्पति मिश्राणाम् आर्तम्। मण्डनमिश्रस्तु सर्वमपि ख्यातिवादं स्पष्टीकरोति, किन्तु तस्य सिद्धान्तो अन्यथा ख्यातौ पर्यवसितो भवति इति अत्र स्वारस्यम्। वाचस्पतिमिश्रो मण्डनमिश्रपृष्ठजीवी इति विद्वांसो मन्यन्ते, परन्तु मण्डनमिश्रस्य अन्यथा ख्यातिवादं वाचस्पतिमिश्रः नैव स्वीचक्रे इति परस्परं के मतिभेदाः भवन्ति इति सच्चिदानन्दमिश्रेण सर्वम् अत्र विचारितं। शङ्कराचार्यमण्डनमिश्रयोरपि कथं परस्परं विमतिः वर्तते। यद्यपि मण्डनमिश्रः शङ्कराचार्यस्य शिष्यतां स्वीचकार इति ज्ञायते, सत्यं वर्तते वा न वा इति अहं नैव सर्वथा जानामि, किन्तु तथापि गुरुशिष्ययोः प्रबलाः मतभेदाः अपि प्रभवन्ति क्वचित् इति अत्र दृश्यते। अत्र स्फोटवादे मण्डनमिश्रस्य यद् व्याख्यानं तेन शङ्कराचार्येण असहमतिः तस्य सर्वथा वर्तते इति सच्चिदानन्दमिश्रेण अत्र विवेचितं। शाङ्कराद्वैते तु शब्दब्रह्मवादस्य कृते स्थानम् अवकाशो वा नैव भवति। मण्डनमिश्रस्य यद् वेदान्तः वर्तते, अद्वैतसिद्धान्तस्तस्यापि वर्तते, किन्तु तत्र शब्दब्रह्मवादः भर्तृहरेः स्वीकृतः इति मण्डनमिश्रस्य कश्चन विशेषः वर्तते। अभिनवगुप्तेनापि परमाद्वैतः अभिनवगुप्तस्यापि वर्तते, किन्तु भर्तृहरेः शब्दब्रह्मवादः तेन स्वीक्रियते इति तत्र कथं सूक्ष्माः विशेषाः भवन्ति एतेषु महत्सु दार्शनिकेषु ज्ञानिजनेषु वा इति सर्वम् अस्य ग्रन्थस्य अध्ययनेन ज्ञायते। महानयं ग्रन्थः प्रणीतः सच्चिदानन्दमिश्रेण सर्वथा स्वागतार्हः वर्तते। अत्र जयन्तभट्टस्य शालिकनाथस्य प्रकरणपञ्जिकायाः वेङ्कटनाथादीनां ये मताः सन्ति तेषां परामर्शः
विहितः स्फोटसिद्धिरिति ग्रन्थो यः वर्तते तत्र मण्डनमिश्रेण स्फोटवादस्य प्रतिपादनं यथा विहितं तेन शङ्कराचार्यस्य मतं कथं भिन्नं जायते इत्यपि अत्र विवेचितम् इति अस्य ग्रन्थस्य सर्वथा प्रकाशनं कश्चन स्वागतार्हः उपक्रमः वर्तते इत्येव एतस्य विषये अहम् उक्त्वा अन्यत् पुस्तकं स्वकीये करतले इदानीं गृह्णामि। एतत् निःशब्दरुधिरम् अत्यन्तं मार्मिकं पुस्तकं वर्तते, काव्यग्रन्थः वर्तते। यथा शीर्षकम् अत्यन्तं मार्मिकं तथैव काव्यानि एतस्मिन् प्रायशः शतप्रायाणि यानि मुक्तक छन्दसि गुम्फितानि काव्यानि कविताः वा सन्ति तानि सर्वाणि तथैव कारुणिकानि बाणवत् हृदये प्रविशन्ति इति वक्तुं शक्यते। प्रणेता अस्य काव्यस्य अरुणरञ्जनमिश्रः वर्तते। अत्र उत्तराधुनिकशतककाव्यम् इति उपशीर्षके लिखितम्। तत् उत्तराधुनिकशतककाव्यम् इति कथनेन को विशेषः इति अहं नैव वेद्मि। निःशब्दरुधिरम् इति शीर्षकम् अलं स्यात्। यत् कथनीयं वर्तते कवितासु तदपि ज्ञायते। विना उत्तराधुनिकवादेनापि कवितानां विशेषः सर्वथा विशदीभवत्येव। अस्य ग्रन्थस्य कविर्वर्तते अरुणरञ्जनमिश्रः, सम्पादकः वर्तते शुभ्रजितसेनः, प्रकाशकः वर्तते संस्कृतपुस्तकभण्डारः। संस्कृतपुस्तकभण्डारः 38 विधानसरणिः, कोलकाता 700006 इति संकेतः वर्तते प्रकाशकस्य। उत्सर्ग इति शीर्षकेण समर्पणवाक्यं कविना सम्पादकेन चात्र योजितं। हाइकू सम्राजां महाकविनां डॉक्टर हर्षदेव माधव महोदयानां बहुकाव्यसर्जन प्रणाङ्कितयो हस्तयोः। अयं कविर्वर्तते अरुणरञ्जनमिश्रः। अतएव हर्षदेव माधवस्य हस्तद्वयं बहु काव्यसर्जनव्रणाङ्कितं पश्यति इति सर्जनायाः वेदनाम् अयं कवि अनुभवति। अरुणरञ्जनमिश्रमहाभागेन यत् निःशब्दरुधिरं शतककाव्यं शुभ्रजितसेनेन विदुषा सुसम्पादितं वर्तते। तत्र अरुणरञ्जनमिश्र कवित्वेन सर्वथा ज्ञायते। एतस्य बहूनि काव्यसङ्कलनानि इतः पूर्वं प्रकाशितानि। मयापि तेषां विषये क्वचित् विमर्शः विहितः। एतस्य काव्यग्रन्थस्य निःशब्दरुधिराख्यस्य विषयः वर्तते विगतस्य 24-द्विसहस्रतमे अब्दे ख्रीष्टीयाब्दे अगस्तमासस्य 9 दिनाङ्के रात्रौ काचित् नवयौवनवती चिकित्सिका आर्जीकर इति चिकित्सालये निर्घृणं व्यापादिता, बलात्कृता च व्यापादिता च। अत्यन्तमेव नरपिशाचैः गृणीतः आचारः विहितः। अकालमृत्युना तस्याः युवत्याः ये स्वप्ना अभवन् तेऽपि कालकवलिताः। अयं कवि अनया दारुणघटनया शोकाकुलः काव्यमिदं प्रणीतवान्। यथा वाल्मीकिः क्रोञ्चवधेन शोकाकुलः मा निषाद प्रतिष्ठां त्वमगमः शाश्वती समाः। यत्क्रौञ्चमिथुनादेकम् अवधिः काममोहितम् इति काव्यं वाल्मीकि मुखात् निःसृतं। तथैव अरुणरञ्जनमिश्रस्य धारावाहिन्याः लेखिन्याः काव्यमिदं निःसृतं वर्तते। अस्मिन् शतककाव्ये समकालसमाजस्य अधःपतितं दारुणं भयङ्करं भयावहं रूपं व्यङ्ग्यमुखेन कविना
चित्रितं यत् कुरूपं चित्रं वर्तते समाजस्य तदत्र साहसिकतया स्फोरितम्। अरुणरञ्जनमिश्रस्य काव्यानां वैशिष्ट्यं भवति अत्यन्तमेव संश्लिष्टाः बिम्बप्रयोगाः। नवीनं बिम्बविधानम् असौ प्रस्तौति। नवीनाः कल्पनाः, नवीना वर्णविच्छित्तिः तत्र भवति। वर्णविच्छित्तिरिति उक्तेन तत्र वर्णानां रङ्गानां योजनं, वर्णानां शब्दानां, शब्देषु ये वर्णाः तेषां योजनम् इति। भाषा अत्यन्तमेव प्रभविष्णुर्वर्तते। सद्यो हृदयं प्रविशति भावगर्भा च भाषा अनेन प्रायोजी। कानिचित् काव्यानि केचन अंशाः वा मया पठ्यन्ते तस्यां रात्रौ बहिर्वटवृक्षे कून्थति आसीदुल्लुकी हिमितां करोति दण्डमात्रसहायकस्य द्वारपालस्य मतिं प्रासादाभ्यन्तरे यदा पुष्पकलिकां विदारयति शिष्णदेवानां ततिः इति शब्दयोजनाया वर्तते। कवेर्मनसि मनस्तापः या वर्तते, आक्रोशो वा वर्तते, विरोधो विक्षोभो या वर्तते, तस्य सर्वस्याभिव्यक्तये उल्लुक्या कुंथनं कुंथति इति लिखितं। मम व्याकरणं दुर्बलं वर्तते, कथं कुंथति इति स्याद इति तु अहं नैव जानामि। कुंथ धातुर्वर्तते, तत्र ह्रस्व उकारः वर्तते इति तु अहं जानामि। कुंथति इति धातुर्वर्तते, तो कुंथति इति क्वचित् भवेत् न वा भवेत्, किन्तु व्याकरणे तथा विचारः अत्र नैव क्रियते। कालिदासेऽपि व्याकरणदोषाः भवन्तु नाम, तेन कालिदासस्य कालिदासत्वं नैव विनश्यति। अरुणरञ्जनमिश्रस्य यत् काव्यस्य प्रभविष्णुता वर्तते सा तु तस्य बिम्बप्रयोगे नवीनविषयचयने कविदष्टौ वर्तते। तिमिरदेहिनाम् अट्टहासः तदा राक्षसदलं कामपि जीवत् कलिकां स्वकक्षे आकृष्य बन्धुभिः सह रात्रिं चतुष्प्रहरिकां भुङ्क्ते। अन्तः पशुत्वं तोषयित्वा नरपशवः सहर्षं भ्रमन्ति चन्द्रसूर्यालोके प्रेम्णा पतङ्गानां सुदर्श्यारण्यके नगरचतुष्पथे हट्टे। तेषां गोपनस्यूतके नेतारः गुण्डाकाः सुन्दर्यो नेत्र्यश्च रक्तनेत्रेङ्गितैः कवलितः दैनिकः संवादालयः अथ च वृत्तपत्रसम्पादकः इति अत्यन्तमेव तेजस्विनी भाषाशैली ओजो गुणः अत्र समुन्मिषन्ति। ते दैत्या उत्पाटयन्ति तस्या हस्तपादान् कुज्झटिका निशीथा स्मरणे इति सर्वम् अत्र हृदय मर्म धारणम् अरुणरञ्जनमिश्रेण लिखितम्। तृतीयं यत् पुस्तकं वर्तते तस्य विषयः दारुणः न वर्तते, ऋतुकाव्यम् एतत् वर्तते। प्रणेता वर्तते व्रजकिशोर त्रिपाठी वर्यः, संपादकः वर्तते वत्सदेशराज शर्मा। षट्सु सर्गेषु सम्पन्नं ऋतुसंहारोपजीवितं ऋतुकाव्यमेतद् वर्तते। एतस्यापि प्रथमं संस्करणम् एषमः षड्विंशत्युत्तरद्विसहस्रतमे अब्दे प्रकाशितम्। अस्य काव्यस्य प्रणेता व्रजकिशोरस्त्रिपाठी दयानिधिपुरशासनं जामुनी गञ्जामम् ओडिशाराज्ये इति स्थाने निवसति। सम्पादकः वत्सदेशराज शर्मा। अयं वैदिकगणाख्यस्य संस्थानस्य सम्पादकाध्यक्षो वर्तते। एतत् काव्यं परिमल पब्लिकेशन्स् देहलीतः प्रकाशितम्। ब्रजकिशोर त्रिपाठी मई मासस्य 24 दिनाङ्के 1619तमे ख्रीस्ताब्दे जनिं लेभे। सावित्री त्रिपाठी वर्यायाः अयं भर्ता। सत्यभामा बालकृष्ण त्रिपाठिनो अयं तनूजः। दयानिधिपुरे गञ्जामनगरे ओडिशाराज्ये जनिं लब्धवान्। राजेन्द्रनगरे लोचपद मार्गे ब्रह्मपुरे गञ्जामनगरे निवसति।
अयं साहित्याचार्य सर्वदर्शनाचार्यश्च वर्तते। शासकीय उच्चतर माध्यमिक विद्यालये अध्यापकः आसीत्, सम्प्रति सेवानिवृत्तः। अयं वैदिकगणाख्यस्य संस्थानस्य संरक्षकः वर्तते। अस्य पुस्तकस्य सम्पादकः देशराज शर्मा वर्तते। असौ देशराज शर्मा अयमपि मई मासे एव जनिं लब्धवान् इति साम्यं। मई मासस्य 22तमे दिनाङ्के 98 ऊनविंशतितमे वर्षे देशराज शर्मा जनिं प्राप्तवान्। विद्यादेवी गुरुदेवयोस्तनुजः। अयं देशराज शर्मा मंजवली ग्रामे निवसति। रेवलसर इति तहसीले मंडी नगरे हिमाचलप्रदेशे। अयं विशिष्ट शास्त्री ससम्मान BA परीक्षे च उत्तीर्णवान्। BA ऑनर्स क्लासिक्स इति परीक्षाम् उत्तीर्य अयं संस्कृतसेवारतः वर्तते। अनेन यानि यानि पुस्तकानि सुगमतया नैव उपलभ्यन्ते विद्वद्भिः, तानि सर्वाणि पुस्तकानि मया उपलम्भनीयानि इति व्रतं गृहीतं। महती सेवा अनेन विधीयते। पुस्तकानाम् आकाङ्क्षा अस्माकम् अनेन पूर्यते। परिमल पब्लिकेशन्तः पुस्तकमिदं प्रकाशितं। तेषां कार्यालयः 27/28 शक्तिनगरे देहल्यां वर्तते। तत्र 11007 इति पिन्कोड् वर्तते। अस्मिन् ऋतुकाव्ये ऋतूनां वर्णनं षण्णामपि ऋतूनां वर्णनं विहितं। मनोहरं वर्णनं विहितं। तत्र नवीनं तथा बहु नास्ति, किन्तु प्रकृतिचित्रणस्य यः संरम्भः कविना विहितः तत्र रमणीयानि चित्राणि उपस्थापितानि। वर्षर्तुरिति सर्गे लिखति कविरयं द्वितीये श्लोके श्यामा पीनपयोधरा मृदुगतिर्झङ्कारनादान्विता रम्या काममना विरोधरहिता तापप्रशान्तिप्रदा सर्वानन्दविधायिनी प्रीतमा विद्युत्प्रभा नर्तकी सा वर्षा तरुणी भुवं प्रविशति ध्यायन्ति तां पार्थिवाः। पार्थिवाः कथं ध्यायन्ति, मानवाः कथं न ध्यायन्ति इति न ज्ञायते, किन्तु कविना लिखितं। किं तत्र क्रियेत? अनुप्रासानां झङ्कारः श्रूयते। क्वचित् क्वचित् वृष्ट्यारष्टिकरी कदा नवगति क्षेत्रस्य पुष्टिप्रदा सृष्टिश्चात्र मनोरमा सृष्टिश्चाद्य मनोरमा कृषिजनैः कृष्टेः गतिर्लक्ष्यते दृष्टेस्तुष्टिविदायिनी तरुततिः पृष्टिर्जरीजृम्भ्यते। मम तथा अज्ञानं जरीजृम्भ्यते यदहं पृष्टिर्नाम का इति न जाने, किन्तु अनेन कविना लिखितम्। अयं विद्वान् वर्तते। पृष्टिरिति शब्दः कदाचित् स्यात् गवेषणीयः। मम सकाशं तथा समयः नास्ति यत् एतादृशानां शब्दानाम् अहं गवेषणं करोमि। अन्ये ये शृण्वन्ति ते कुर्वन्तु। हेमन्तकालस्य वर्णनारम्भे परिवेशस्य परिवर्तनं विलोक्य कविः अभिव्यक्तिं करोति। हेमन्तागमनात् प्रशान्तसमयो मासेधुना कार्तिके मेघे दुर्बलता जले विमलता कुल्या कुले क्षीणता शस्ये सुन्दरता कृशौ सरसता ब्राह्मक्षणे शीतता वायौ शीतलता वनौ रुचिरता खे स्वच्छता दृश्यते इति एकावली अलङ्कारस्य प्रयोगः कृतः, साधुप्रयोगः कृतः। शीतस्य प्राबल्यं कथं जरीजृम्भते इति जनाः अनुभवन्ति, किन्तु ये युवजनाः सन्ति ते स्वकीयां प्रीतमां आलिङ्ग्य सुखं शेरते। एतदपि वर्णनं प्राचीनकाव्येषु बहुशः प्राप्यते एव। तापो भाति सदाङ्गना भुजयुगे तस्याश्च रक्ताधरे तत्कट्यां च तदीय हंसगमने कण्ठे कटाक्षायने शीतं याति भयात् क्षणेन वपुषो वामे सुवामा यदि साक्षात् तापकरी विना रविकरं वह्ने शिखां कम्बलं। वामे सुवामा इति इत्यादयः वामे सुवामा इति प्रयोगाः सुश्लिष्यन्ते। क्वचित् क्वचित् कृषकाणां क्षेत्राणां च उल्लेखः अनेकत्र अनेन विहितः।
कृषि कथं प्रभाविता भवति ऋतुचक्रेण इति वर्णितम्। आधुनिकग्रामजीवनस्य चित्राणि क्वचित् अंकितानि इति विशेषः अत्र वर्तते। तेन क्वचित् समकालिकः बोधः अत्र जागर्ति। केचित् ते मनसा केचित् ते मनमानसाश्च कृषका आलोक्य भूमेर्मृदं तत्केदारपटं विकृष्य नितरां छित्त्वा खनित्रैर्मुहुः उद्दालैः फलजीविनः सयतनं संशोध्य शीते पितां बीजान्यत्र मुदा वपन्ति चपलं तत्क्षेत्रशस्यार्थिनः इति वर्णनानि यानि यानि कृतानि तत्र विवरणबाहुल्यं वर्तते। तथा सूक्ष्मेक्षिका न वर्तते यथा महाकवीनां दृष्टौ क्वचित् भवति। ऋतुवर्णनेऽपि यादृशानि उपमानानि बिम्बाश्च महाकविः प्रयुज्यन्ते तथा तु नास्ति, किन्तु कवेः प्रयासः वर्तते। मनोहरं काव्यम् अनेन ग्रथितम् इति सर्वथा साधु आधारः अयं कविर्वर्तते, अस्य स्वागतं करोमि इत्येव उक्त्वा अत्र विरमामि। सर्वेभ्यो धन्यवादांश्च वितरामि। सर्वेभ्यो नमो नमः। यैः ग्रन्थकारैः एतानि पुस्तकानि प्रेषितानि ते ग्रन्थकाराः सर्वे अभिनन्दनीयाः सन्ति। अधिकानि पुस्तकानि अहं पठितुं नैव शक्नोमि, मम नेत्रेन्द्रियदौर्बल्यं वर्तते, किन्तु भूयो भूयो निषिद्धाः अपि कवयः ग्रन्थकाराश्च प्रेषयन्ति। यथा कथञ्चित् पठामि, यथा कथञ्चित् यदनुभवामि तद्वच्मि। अत्र यत्किमपि मया स्खलितं, स्खलनानि वा विहितानि तानि सर्वाणि क्षन्तव्यानि। नमो नमः, धन्यवादाः।